ಓಂ ಪ್ರಾಣಾನಾಜಮ್ಯ पूर्वोच्चरित एवं गुणविशेषण विशिष्टायाम् अस्यां शुभदितो श्री भगवदाज्ञया भगवत्कैंकर्यरूपं श्रीमन्नारायणप्रीत्यर्थं स्थलशुद्ध्यर्थं मन्दिरमण्टपशुद्ध्यर्थं सकलद्रव्यशुद्ध्यर्थं भगवतः श्रीलक्ष्मीनृसिंह श्रीविजयलक्ष्मी देव्याः सन्निधौ भगवद्वासुदेवपुण्याः वाचनं करिष्ये। ओम आपः आपस्सोम शिवास्त आपस्सन्तु ओम गन्धाः सुगन्धाः पान्तु ओम अक्षताः ओम पान्तु अक्षताः ओम सुमनसः सौमनस्यमस्तु ओम दर्भाः ओम दर्भाः सुदर्भाः पान्तु ओम दक्षिणाः ओम दक्षिणाः सुदक्षिणाः पान्तु ओम समाहित मनसा स्मः ओम प्रसीदन्तु भवन्तः प्रसन्ना स्मः ओम समाहितमनसा स्मः ओम करके ओम करके तेंगा हेल्प ओम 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 नमश्चक्राय विद्महे सहस्रज्वालाय धीमहि तन्नो अस्त्रः प्रचोदयात्। ओम अस्त्राय फट् ओम शक्त्यै वौषट् सहस्रारहुं फट् ओम सहस्रारहुं फट् ओम सहस्रारहुं फट् ओम सहस्रारहुं फट् ओम नमो भगवते सुदर्शनाय आगच्चागच्चा इति सुदर्शनमाबाह्य ओम अर्घ्यं ध्यायामि ओम सुदर्शनाय भगवते नमः आवाहयामि ध्यायामि आवाहयामि आसनं समर्पयामि। पद्मा शंख चक्र गदा वनमान मुद्रां पादाग्रे गरुडमुद्रां कड़सोपरि चक्रमुद्रां दर्शयेत्। ओम आवाहयामि ध्यायामि आवाहयामि आसनं समर्पयामि। ओम पादयोः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि। ओम स्नपयामि स्नानांगम आचमनीयं समर्पयामि उपवीतार्थे अस्त्रार्थे अक्षतान् समर्पयामि उपवीतार्थे अक्षतान् समर्पयामि गन्धं धारयामि पुष्पाणि समर्पयामि धूपमाग्रापयामि। ओम धूपमाग्रापयामि दीपं दर्शयामि दीपं दर्शयामि। ओम यथा भागशः कदलीफलद्वयं निवेदयामि सकर्पूरं ताम्बूलं निवेदयामि। ओम सर्वोपचार पूजार्थे अक्षतान् समर्पयामि। ओम भवद्भिरनुज्ञातः पुण्याहं वाचयिष्ये। ओम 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 परमधामावस्थित मदनुग्रहकाम्ययो अधिमत सिद्धिद शरीरों नमः। ओम सुदर्शनं ध्यायामि।
ओम भगवानेव स्वशेषभूतेन मया स्वीयैः एव कल्याणतमैः औपचारिक सांस्पर्शिका आभ्यव्यवहारिकादिलक्षणैः तैस्तैर्भोगैः सर्वपरिच्छदान्वितम् आत्मानं प्रीतं कारयितुम् उपक्रमते। ओम भगवतो बलेन ओम भगवतो वीर्येण ओम भगवतस्तेजसा भगवतः कर्मणा भगवतः कर्म करिष्यामि। ओम भगवान् वासुदेवः पवित्रं तत्पादो पवित्रं तत्पादोदकं पवित्रम्। ओम तत्सत् पुण्याहं भवन्तो ब्रुवन्तु ओम पुण्याहम्। ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। य एवं भगवन्तं वासुदेवन्तं विदुः येनैवं विदुः न ते विदुः। येषा कृतिरेष भगवान् वासुदेवः येषा कृतिरेष भगवान् संकर्षणः येषा कृतिरेष भगवान् प्रद्युम्नः येषा कृतिरेष भगवान् अनिरुद्धः। ओम पुरुषः प्रियताम् सत्यः प्रियताम् अच्युतः प्रियताम् अनन्तः प्रियताम् भगवती श्रीः प्रियताम् भगवती नीला प्रियताम्। ओम शुद्धजेस्तु परो देवो वासुदेवोस्तु शुद्धजे संकर्षणः शुद्धजेस्तु प्रद्युम्नश्चास्तु शुद्धजे शुद्धजेस्त्वनिरुद्धोऽपि केशवश्चास्तु शुद्धजे नारायणोस्तु विश्वेशः शुद्धजे सर्वकर्मसु शुद्धजे माधवश्चास्तु सर्वलोकहिते रतः गोविन्दशुद्धजे चास्तु परमात्मा सनातनः शुद्धजे विष्णुरस्त्वाद्यः शुद्धजे मधुसूदनः सर्वलोकहितो देवः शुद्धजेस्तु त्रिविक्रमः वामनः शुद्धजे चास्तु श्रीधरोऽद्यास्तु शुद्धजे शुद्धजेस्तु हृषीकेशः पद्मनाभोस्तु शुद्धजे शुद्धजे पद्मनाभोस्तु शुद्धजेस्तु सदा ध्रुवः अनन्तः शुद्धजे चास्तु शक्त्यात्मा चास्तु शुद्धजे सर्वकर्मसु चैवास्तु शुद्धजे मधुसूदनः सदा विद्यादिदेवोस्तु शुद्धजे कपिलस्तथा शुद्धजे विश्वरूपोस्तु शुद्धजेस्तु विहङ्गमः क्रोधात्मा शुद्धजे चास्तु शुद्धजे बडबाननः शुद्धजेस्तु सदा धर्मः चास्तु वागीश्वरस्तथा देव एकार्णवशयाः शुद्धजेस्तु निरन्तरम् शुद्धजेस्तु सदा धर्मः कूर्मः पातालधारकः वराहः शुद्धजे चास्तु नारसिंहोस्तु शुद्धजे अमृताहरणश्चास्तु शुद्धजे सर्वकर्मणाम् श्रीपतिः शुद्धजे चास्तु कान्तात्मा चास्तु शुद्धजे शुद्धजे राहुजिच्चास्तु कालनेमिघ्नये च पारिजातहरश्चास्तु लोकनाथोस्तु शुद्धजे सर्वत्र शुद्धजे चास्तु दत्तात्रेयो महाप्रभुः न्यग्रोधचायी भगवान् शुद्धजे चास्तु सर्वदा एकशृङ्गतनुश्चास्तु वामनश्चापि शुद्धये त्रिविक्रमः शुद्धयेस्तु शुद्धयेस्तु सदा नारायणः शुद्धयेस्तु हरिः कृष्णश्च शुद्धये ज्वलत्परुषुदृग्रामः शुद्धयेस्तास्तु सर्वदा रामश्च शुद्धये चास्तु वेदविद्भगवांस्तदा शुद्धयेस्तु सदा कल्की सर्वदोषक्षयङ्करः शुद्धयेस्तु सदा धर्मः शयनः प्रभुः शुद्धये सन्तु सर्वेषां सर्वे सर्वत्र सर्वदा एते सर्वे सदा देवाः शान्तये सन्तु पूजिताः शुद्धये पुष्टये सन्तु सिद्धये भक्तये च शिवाय मुक्तये सन्तु शुद्धये सर्वकर्मणां देशिकानां च स्थानानामपि सर्वदा पुत्रमित्रकलत्राणां दासीदासगवामपि वेदशास्त्रागमादीनां व्रतानाम् इष्टसम्पदां मनोरथानां सर्वेषां गुणानां सन्तु सर्वदा आयुष्यारोग्यमेधानां धनधान्यादिसम्पदा पुष्टानामणिमादीनां गुणीनां श्रेयसामपि राज्ञो जनपदस्यापि यजमानस्य मन्त्रिणां वैष्णवानां विशेषेण परत्रहितमिच्छतां पंचकालविशुद्धानां सत्त्वस्थानां शुभात्मनां स्वस्त्यस्तु च शिवञ्चास्तु शुभञ्चापि पुनः पुनः अविघ्नमनिशञ्चास्तु दीर्घमायुष्यमस्तु नः समाहितं मनश्चास्तु सम्पदश्चोत्तरोत्तरम् पुण्याहं शुद्धये चास्तु वासुदेवादिमूर्तयः शङ्खचक्रगदा पद्मयुक्तः सर्वेश्वरेश्वरः प्रियतां भगवान् देवो लाङ्गली प्रियतां सदा प्रद्युम्नः प्रियतां नित्यं निरुद्धः सुरेश्वरः
नारायणः सुरेशोऽस्तु कर्मणां पूर्णाय च न्यूनाधिकानां शान्त्यर्थं प्रियतां भगवान् विभुः न्यूनाधिकानां शान्त्यर्थं प्रियतां विभुः ॐ पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं ॐ स्वस्ति भवन्तो ब्रुवन्तो ॐ वृद्धि भवन्तो ब्रुवन्तो रुध्यतां कर्म समृद्धिः ॐ अर्घ्यजलात् किञ्चित् स्वीकृत्य ॐ शान्तिः ॐ शान्तिः अस्तु ॐ शान्तिः अस्तु ॐ पुष्टिः अस्तु ॐ तुष्टिः ॐ अविघ्नम् ॐ ऐश्वर्यम् ॐ आरोग्यम् ॐ शिवं कर्म अस्तु ॐ शतधारम् ॐ शतधारं सहस्रधारम् अपरिमितधारम् अच्छिद्रम् अनन्तम् अव्ययम् अरिष्टम् अच्युतम् अक्षय्यम् परमं पवित्रम् ॐ भगवान् वासुदेवः पुनातु ॐ स्थानानि देशानि सहस्रबाहुः वरेण्यनाम विरजांसि नाम तेभ्यो नमस्ते मधुसूदनाय तत्राभिमानं परिरक्षयन्तम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं शन्नो अस्तु द्विपदे ॐ चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः